प्रियाः बालाः नमस्कारः। अद्य वयं इष्टिकाभिः निर्मितं भवनम् इति चतुर्थकक्षायाः प्रथमपाठं पठामः। पश्चिमबङ्गराज्यस्य मुर्शिदाबादस्य जागृतिविद्यालयस्य एषा सत्यकथा अस्ति। यदा विद्यालयभवनस्य निर्माणं प्रचलति स्म तदा भित्तिषु कुट्टिमेषु च इष्टिकानां विन्यासः रचनीयः इति योजना कृता। एतत् कार्यं जमालः कालूः पियारः च इति एतैः राजशिल्पिभिः करणीयम् आसीत्। ते अस्य विद्यालयभवनस्य रचनां विशेषरूपेण कर्तुम् इच्छन्ति स्म, अतः एव ते अन्यैः मित्रैः सह मुर्शीदकुलीखानस्य पुरातनं समाधिस्थलं द्रष्टुं गतवन्तः। चित्रं पश्यन्तु। अस्मिन् भवने प्रायः 2000 शोभनानां इष्टिकानां विन्यासेन निर्मितः दीर्घः कुट्टिमः दृश्यते खलु। प्रायः 300 पूर्वतनाः शिल्पिनः एतं कुट्टिमं निर्मितवन्तः। सावधानं पश्यन्तु। अधः दत्तानां 5 कुट्टिमानां विन्यासः कथं रचितः अस्ति इति। एतद्दृष्ट्वा सर्वे शिल्पिनः उत्साहेन प्रत्यागतवन्तः। जमालः उक्तवान्, ओ, तेषु दिवसेषु इष्टिकाभिः अतीवसुन्दरान् विन्यासान् रचयन्ति स्म, वयं तु एतत् सर्वं विस्मृतवन्तः एव। आगच्छन्तु, वयमपि विद्यालयस्य कुट्टिमे कतिचन नूतनान् विन्यासान् रचयामः। एकैकः अपि शिल्पी विभिन्नरीत्या विन्यासानां रचनाम् अकरोत्। विद्यालयः स्वकीयेन अनेन सुन्दरेण भवनेन गर्वम् अनुभवति। अधुना बालाः तस्मिन् कुट्टिमे क्रीडन्ति गायन्ति च, तथैव नूतनान् विन्यासान् स्वयमपि रचयन्ति। अधः दत्तान् विन्यासान् पश्यन्तु। एतेषु कः विन्यासः वृत्ताकारः अस्ति? ञ इति विन्यासः वृत्ताकारः अस्ति, सत्यं खलु? इदानीं वयम् इष्टिकायाः चित्रं कथं करणीयम् इति पश्यामः। अत्र एकस्याः एव इष्टिकायाः 2 चित्रे स्तः। प्रथमे चित्रे वयम् इष्टिकायाः एकमेव तलं द्रष्टुं शक्नुमः। द्वितीये चित्रे त्रीणि तलानि दृश्यन्ते। एकस्याम् इष्टिकायां कति तलानि भवन्ति? 6 तलानि भवन्ति। किम् एतेषु किमपि तलं वर्गाकारम् अस्ति? एतेषु किमपि तलं वर्गाकारं नास्ति, अपि तु सर्वाणि तलानि आयताकाराणि सन्ति। अधः निर्मितासु आकृतिषु का आकृतिः इष्टिकायाः तलं दर्शयति? शुद्धसूचकचिह्नेन अङ्कनं कुर्वन्तु। अत्र तृतीयं चित्रम् अन्तिमं चित्रं च इष्टिकायाः तलं दर्शयति। तत्र शुद्धसूचकचिह्नेन अङ्कयन्तु। अधः दत्तेषु किं चित्रम् इष्टिकायाः अस्ति? शुद्धसूचकचिह्नेन अङ्कनं कुर्वन्तु। अत्र द्वितीयं चतुर्थं च चित्रम् इष्टिकायाः अस्ति, तत् शुद्धसूचकचिह्नेन अङ्कयन्तु। किं भवान् अस्याः मञ्जूषायाः तादृशं चित्रं निर्मातुं शक्नोति यस्मिन् 4 तलानि दृष्टानि भवेयुः? न, चित्रे वयं
मञ्जूषायाः त्रीणि एव तलानि द्रष्टुं शक्नुमः। एकस्मिन् दिवसे मुनिया जैनबः च इष्टिकाभिः सह क्रीडन्तौ आस्ताम्, तथा च पृथक् पृथक् भित्तिनिर्माणं कुर्वन्तौ आस्ताम्। उभौ अपि भिन्नभिन्नप्रकारेण भित्तिनिर्माणं कृतवन्तौ। ताभ्यां निर्मितं भित्तिद्वयं पश्यन्तु। अत्र का भित्तिः दृढतरा तिष्ठति इति भवन्तः चिन्तयन्ति? जैनबेन निर्मिता भित्तिः दृढतरा तिष्ठति। यथा मुनिया कृतवती, तथा कदापि शिल्पिनः एकस्याः उपरि अपरम् इष्टिकां न स्थापयन्ति। तथा स्थाप्यते चेत् भित्तिः दृढा न तिष्ठति। अत्र त्रीणि चित्राणि दत्तानि सन्ति, येषु इष्टिकानां पृथक् पृथक् विन्यासाः दृश्यन्ते। किं भवान् इष्टिकानां स्थापनस्य अर्थात् संयोजनस्य शैल्यां भेदं द्रष्टुं शक्नोति? इष्टिकायाम् एकं तलं विशालं भवति, द्वितीयं तदपेक्षया लघु, तृतीयं च इतोपि लघु भवति। अन्यानि त्रीणि तलानि एतेषां सदृशानि भवन्ति। प्रथमे चित्रे यथा वयम् इष्टिकानां विशालतमं तलं द्रष्टुं शक्नुमः, तथा ताः स्थापिताः। द्वयोः इष्टिकयोः मध्ये तृतीया इष्टिका एवं संयोजिता यथा वयं तस्य लघुतमं तलं द्रष्टुं शक्नुमः। द्वितीये चित्रे इष्टिकानां मध्यमवैशालयुक्तं तलं यथा दृश्येत तथा स्थापितम्। द्वयोः इष्टिकयोः मध्ये तृतीयायाः इष्टिकायाः लघुतमं तलं यथा दृश्येत तथा स्थापितम्। तृतीये चित्रे एकस्यां पङ्क्तौ सर्वासाम् इष्टिकानां लघुतमं तलं यथा दृश्येत तथा ताः स्थापिताः। तदुपरि पङ्क्तौ इष्टिकानां मध्यमवैशालयुक्तं तलं यथा दृश्येत तथा सर्वाः इष्टिकाः स्थापिताः। ये शिल्पिनः जागृतिविद्यालयं निर्मितवन्तः, ते विभिन्नप्रकारकाणां जालिकानाम् अपि विन्यासान् भित्तिषु निर्मितवन्तः। अधः दत्ते चित्रद्वये जालिकानां कति विन्यासान् भवान् द्रष्टुं शक्नोति? प्रथमचित्रे मध्यभागे एकः विन्यासः, पार्श्वे च अपरः विन्यासः अस्ति। द्वितीयचित्रे त्रयः विन्यासाः सन्ति। आहत्य चित्रद्वये जालिकानां पञ्चविन्यासाः सन्ति। इदानीम् अधः दत्तं भित्तेः यच्चित्रम् अस्ति, तस्मिन् कासुचित् इष्टिकासु रक्तवर्णं पूरयित्वा स्वकीयं जालिकाविन्यासं करोतु। एतच्चित्रं पश्यतु, अत्र गवाक्षः दृश्यते खलु? इदानीम् अधः दत्ते चित्रे इष्टिकासु कृष्णवर्णस्य लेपनेन स्वयं गवाक्षस्य निर्माणं करोतु। एतस्मिन् चित्रे जालिकानां विन्यासं पश्यन्तु। एतत् केरलस्य एकस्य ग्रन्थालयभवनस्य चित्रम्। एतच्चित्रं सावधानं पश्यन्तु। अत्र भित्तौ इष्टिकानां कोणैः त्रिभुजानां रचना कृता अस्ति। एतस्मिन् चित्रे वृक्षं परितः त्रिभुजाकारे इष्टिकाः स्थापिताः सन्ति। एतच्चित्रं फैजाबादस्य एकस्य विद्यालयस्य अस्ति। अत्र इष्टिकाभिः तोरणस्य आकृतिं निर्मितवन्तः। अधः दत्तं चित्रं पश्यन्तु। अत्र सेतौ तोरणस्य आकृतिं निर्मितवन्तः।
एतत् चित्रम् ओरछातः स्वीकृतम् अस्ति। पश्यतु अत्र द्वारस्य उपरि तोरणस्य रचना कीदृशी अस्ति। अस्य नाम अपि मनोहरम् अस्ति, अवगुण्ठनतोरणम् इति। अस्य गवाक्षस्य जालिका सुन्दरी अस्ति खलु। एषा तनुइष्ठिकाभिः निर्मिता अस्ति। जागृतिविद्यालयस्य शिल्पिनौ जमालः कालू च उक्तवन्तौ यत् तयोः पितामहः नानाविधानाम् इष्टिकानां प्रयोगं करोति स्म। केचन प्रकाराः अधः विद्यमाने चित्रे दर्शिताः। कस्याः इष्टिकायाः वर्तुलाकारः उपान्तः अस्ति? प्रथमे इष्टिकाद्वये वर्तुलाकारः उपान्तः अस्ति। दीर्घतमायाः इष्टिकायाः कति तलानि दृश्यन्ते? दीर्घतमायाः इष्टिकायाः त्रीणि तलानि दृश्यन्ते। किं कस्याश्चित् इष्टिकायाः षडधिकानि तलानि सन्ति? कस्याः अपि इष्टिकायाः षडधिकानि तलानि न सन्ति। इदानीम् एकाम् इष्टिकां गृहीत्वा तस्याः मापनं करोतु। तस्याः दीर्घता कियती अस्ति? तस्याः विस्तृतिः कियती अस्ति? तस्याः औन्नत्यं कियत् अस्ति इति वदतु। अधः इष्टिकानाम् अङ्गारकुण्डस्य चत्वारि चित्राणि दत्तानि, किन्तु तानि क्रमेण न सन्ति। अत्र उचितः क्रमः कः? आदौ ग इति चित्रे भूमिं खनित्वा मृत्तिकां निष्कासयन्तः सन्ति। ततः परं घ इति चित्रे मृत्तिकाम् आयताकारस्य पात्रे स्थापयन्तः सन्ति। तदनन्तरं ख इति चित्रे निर्मिताम् इष्टिकां पङ्क्तिशः स्थापयन्ति। अन्ते क इति चित्रे वयम् इष्टिकानां पङ्क्तीः द्रष्टुं शक्नुमः। किं भवता कदापि इष्टिकानाम् अङ्गारकुण्डाः दृष्टाः? किं भवता कदापि अनुमानं कृतं यत् तत्र कति इष्टिकाः भवितुं शक्नुवन्ति? भारते इष्टिकानाम् अनेकाः पाकपुट्टयः सन्ति, सहस्रसङ्ख्यकाः अथवा कदाचित् शतसहस्राधिकाः। किं भवान् अनुमानं कर्तुं शक्नोति यत् एषा कियती दीर्घा सङ्ख्या अस्ति? एषा सङ्ख्या 100,000 इति कथ्यते। भजनः इष्टिकाः क्रेतुं गतवान्। तेन ज्ञातं यत् इष्टिकानां मूल्यं सदा सहस्रस्य इष्टिकानां गणनया भवति इति। विभिन्नप्रकारस्य इष्टिकानां मूल्यानि अपि विभिन्नानि भवन्ति। यथा प्राचीनाः इष्टिकाः चेत् 1,000 इष्टिकानां मूल्यं 200,000 रूप्यकाणि सन्ति। ईण्टापुरस्य नूतनाः इष्टिकाः चेत् 1,000 इष्टिकानां मूल्यं 800,000 रूप्यकाणि सन्ति। ब्रिकाबादस्य नूतनाः इष्टिकाः चेत् 1,000 इष्टिकानां मूल्यं 2,000 रूप्यकाणि सन्ति। भजनः ब्रिकाबादस्य नूतनानाम् इष्टिकानां क्रयणं कर्तुं निश्चयं कृतवान्। सः 3,000 इष्टिकाः क्रीतवान्। तेन कति रूप्यकाणि दत्तानि वक्तुं शक्नुवन्ति वा? 1,000 इष्टिकानां मूल्यं 2,000 रूप्यकाणि सन्ति। तर्हि 3,000 इष्टिकानां मूल्यं 6,000 रूप्यकाणि भवन्ति। यदि सः 500 प्राचीनाः इष्टिकाः क्रेतुम् इच्छति तर्हि कति रूप्यकाणि दास्यति?
प्राचीनानां एकसहस्रस्य इष्टिकानां मूल्यं 200+1000 रूप्यकाणि सन्ति। तर्हि 500 इष्टिकानां मूल्यं भवति 600 रूप्यकाणि। छात्राः, एषः पाठः अत्रैव सम्पन्नः। अग्रिमे पाठे वयं पुनः मेलिष्यामः। धन्यवादः।